अस्ति गोदावरी तीरे साल्मली तरुः तत्र नाना दिग्देशाद् आगत्य रात्रौ पक्षिणो निवसन्ति अथ कदाचिद् अवसन्नायां रात्रौ लघुपतनक नामा वायसः प्रबुद्धः आयन्तं व्याधम् अपश्यत् सः तदनुसरण क्रमेण व्याकुलश्चलितः अथ तेन व्याधेन तण्डुलान् विकीर्य जालं विस्तीर्णम् सः च प्रच्छन्नो भूत्वा स्थितः तस्मिन्नेव काले चित्रग्रीव नाम कपोतराजः सपरिवारो बिहति विसर्पन् तान् तण्डुलकणान् अपश्यत् ततः कपोतराजः तण्डुलकणलुब्धान् कपोतान् प्रति आह कुतोऽत्र निर्जने वने तण्डुलकणानां सम्भवः तन्निरूप्यतां तावत् भद्रमिदं न पश्यामि तद्वचनं श्रुत्वा कश्चित् कपोतः सदर्पम् आह आह किमेवम् उच्यते वृद्धानां वचनं ग्राह्यम् आपत्काले उपस्थिते सर्वत्रैव विचारे तु भूजनेऽप्यप्रवर्तनम् एतत् श्रुत्वा सर्वे कपोतास्तत्र उपविष्टाः अनन्तरं सर्वे जालेन बद्धाः बभूव ततः तस्य वचनात् तत्रावलम्बिताः तं सर्वे तिरस्कुर्वन्ति तस्य तिरस्कारं श्रुत्वा चित्रग्रीव उवाच नायम् अस्य दोषः विपत्काले विस्मयः एव कापुरुषलक्षणम् तदत्र धैर्यमवलम्ब्य प्रतीकारश्चिन्त्यताम् इदानीम् एवं क्रियताम् सर्वैः एकचित्ती भूय जालमादाय उड्डीयताम् इति विचिन्त्य पक्षिणः सर्वे जालमादाय उत्पतिताः अनन्तरं स व्याधः सुदूरात् जालापहारकान् तान् अवलोक्य पश्चात् धावन् अचिन्तयत् संहतास्तु हरन्ति मे मम जालं विहङ्गमाः यदा तु विवदिष्यन्ते वशमिष्यन्ति मे तदा ततस्तेषु चक्षुर्विषयाति क्रान्तेषु पक्षिषु स व्याधो निवृत्तः अथ लुब्धकं निवृत्तं दृष्ट्वा कपोतः उचु किम् इदानीं कर्तुम् उचितम् अस्माकं मित्रं हिरण्यको नाम मूषकराजो गण्डकीतीरे चित्रवने निवसति सोऽस्माकं पाशान् छेत्स्यति इत्यालोच्य सर्वे हिरण्यकविवरसमीपं गताः ततो हिरण्यकः तद्वचनं प्रत्यभिज्ञाय ससम्भ्रमं बहिर्निःसृत्य अब्रवीत् पुण्यवान् अस्मि प्रियसुहृन् मे चित्रग्रीवा समायाता पाशबद्धान् चैतान् दृष्ट्वा सविस्मयः उवाच सखे किमेतत् सखे अस्माकं लोभस्य फलमेतत् एतत् श्रुत्वा हिरण्यकः चित्रग्रीवस्य बन्धनं छेत्तुं सत्वरम् उपसर्पति तेन सर्वेषां बन्धनानि छिन्नानि ततो सर्वान् सम्पूज्य आह सखी चित्रग्रीव सर्वथा अत्र जालबन्धन विधौ दोषम् आशंक्य आत्मनि अवज्ञा न कर्तव्या इति प्रबोध्य आतिथ्यं कृत्वा चित्रग्रीवः तेन सम्प्रेषितो यथेष्ट देशान् सपरिवारो ययौ